ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 6 श्लोका 3। ग्रीवा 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 महः तव महः तव महः तव महस्तव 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 मुखं च मुखं च मुखं च जनः तपः तु जनः तपः तु जनः तपः तु जनस्तपस्तु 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 ग्रीवा महस्तव ग्रीवा महस्तव ग्रीवा महस्तव मुखं च मुखं च मुखं च जनस्तपस्तु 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 ग्रीवा महस्तव मुखं च जनस्तपस्तु ग्रीवा महस्तव मुखं च जनस्तपस्तु ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं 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 शिरः तव शिरः तव शिरः तव शिरस्तव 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 फालं शिरस्तव फालं शिरस्तव फालं शिरस्तव समस्तमयस्य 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 सत्यं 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 समस्तमयस्य सत्यं समस्तमयस्य सत्यं समस्तमयस्य सत्यं फालं शिरस्तव फालं शिरस्तव फालं शिरस्तव समस्तमयस्य सत्यं समस्तमयस्य सत्यं समस्तमयस्य सत्यं फालं शिरस्तव समस्तमयस्य सत्यं फालं शिरस्तव समस्तमयस्य सत्यं फालं शिरस्तव समस्तमयस्य सत्यं ग्रीवा महस्तव मुखं च जनस्तपस्तु ग्रीवा महस्तव मुखं च जनस्तपस्तु ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यं फालं शिरस्तव समस्तमयस्य सत्यं फालं शिरस्तव समस्तमयस्य सत्यं ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यं ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यं ग्रीवा महस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं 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 जगन्मयतनो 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 जगदाश्रितैः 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 एवं जगन्मयतनो एवं जगन्मयतनो एवं जगन्मयतनो जगदाश्रितैः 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 एवं जगन्मयतनो जगदाश्रितैः एवं जगन्मयतनो जगदाश्रितैः एवं जगन्मयतनो जगदाश्रितैः अपि अन्यैः अपि अन्यैः अपि अन्यैः अप्यन्यैः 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 निबद्धवपुषे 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 अप्यन्यैर्निबद्धवपुषे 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 भगवन् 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 नमः ते नमः ते नमः ते नमस्ते
नमस्ते नमस्ते भगवन् नमस्ते भगवन् नमस्ते भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे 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 भगवन् नमस्ते भगवन् नमस्ते भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः एवं जगन्मयतनो जगदाश्रितैः एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं च शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते